तस्य समाधानं जातम्। जी 30 क्षणानाम् एका कला भवति, न 30 कलानाम् एकं क्षणं भवति। 30 क्षणानाम् एकः मुहूर्तः भवति। 12 मुहूर्तः 15 आहनानि, 15 15 दिवसानि, 15 रात्रयः आहत्य 15 पक्षः, 15 इति दिनपरिमितं पक्षः भवति। पक्षद्वयेन एकः मासः भवति। संवत्सरो मानुषस्तु तैर्द्वादशभिरिष्यते। तैः मासैः, 12 मासैः मानुषः संवत्सरः इष्यते। जी ये प्रसङ्गः स्मर्यते। जी जी श्रीनिवासः जी भगवान् समीचीनं। कथयति यदि अस्य यः सर्गः प्रतिसञ्चरः प्रतिसञ्चरः इति अनयोः अन्तराले यत्र धेनुवत् शस्यादि परिपाकहेतु या कालः भवति, स एव कालः अधेनुः सर्वं पोषणाय संहाराय यद्भवति तत् उभयोः कालस्य कियत् अन्तरालं कीदृशः उभयोः अन्तर्वर्ती कालस्य मानं किमस्ति इति दुर्वाससा पृष्टः। अहिर्बुधिनश्च भगवान् एवं समाधत्ते। ते 15 पक्षस्यात् पक्ष्वो 2 मास इष्यते। संवत्सरो मानुषस्तु तैर्द्वादशभिरिष्यते। काम्यः षोडशभिः तैस्तु काम्याब्दानां तथा मुने अग्रे त्रुटितम् अस्ति। विद्याधेनुरधेनुश्च भवेत् कालेन तावता अधेन्वां तु ततस्तस्यां चिकीर्ष्ये प्रतिसञ्चरे। धेनु अधेनु इति नाम स्पष्टं भवति न वा? धेनुस्तु गौर्भवति। धेनुः अत्र धेनुवत् यदानीं सृष्टिकाले उत्पन्नस्य प्रपञ्चस्य शस्यादिवत् यथा मेघेन यत् सेचनं भवति तस्य पुष्ट्यर्थं जी पोषणार्थं सस्यादिसृष्टये धेनुरभवन् मेघरूपिणी। सा मूलप्रकृतिः, विद्या मूलप्रकृतिः। अत्र अस्मिन् पक्षे महालक्ष्मी भगवती सृष्टिकाले सा धेनुवत् पोषणाय भवति और संहारकाले अधेनुवत् शोषणाय भवति, संहाराय भवति। तो संहार और सृष्टि इत्यनयोरन्तराले कीदृशः तत् कालपरिमाणः कीदृशः भवति, परिमाणं कीदृशं भवति इति अत्र मीमांसितम् चतुर्भिः श्लोकैः। काम्य षोडशभिस्तैस्तु काम्याब्दानां तथा मुने अग्रे त्रुटितम् अस्ति। क्वापि अस्य अग्रिमः भागः न विद्यते। विद्या धेनुः अधेनुश्च भवेत् कालेन तावता। तावता कालेन विद्या धेनुः भवति, अधेनुश्च भवति। अधेन्वां तु ततस्तस्यां चिकीर्ष्ये प्रतिसञ्चरे। धेनुः पुरा प्रोक्तं सस्यादि सेचनाय, सस्यादीनां सस्यादिसृष्टये, सस्यं धनधान्यम् इत्यादीनां सृष्टये मेघरूपिणी धेनुर्भवति। धेनुः अत्र मन्ये कामधेनु एव तावत्, कामधेनुसदृशं। धेनुरधेनुश्च भवेत् कालेन तावता अधेन्वां तु ततस्तस्यां चिकीर्ष्ये प्रतिसञ्चरे। प्रतिसञ्चरस्य चिकीर्षायां सा अधेनु भवति, अधेनुवत् भवति, अर्थात् शोषणाय तत्र प्रतिसञ्चरे सर्वं नीरसं भवति। अस्य 12मे स्कन्धे अस्य वर्णनं वर्तते पृथिव्यादीनां लयः कथं भवति। अत्र अनया रीत्या अपि कश्चित् भेदः वर्तते, किन्तु मुख्यतस्तु एक एव प्रसङ्गः। नीरसं शुष्कमेवासि जगदेतच्चराचरं महावातेन संशुष्कं दग्धं च महाग्निना। एतत् जगत् चराचरं नीरसम् आसीत्, केवलं पार्थिवं तत्र शुष्क गोमयपिण्डवत् आसीत्।
महावातेन संशुष्कं संदग्धं च महाग्निना महासंवर्तक वातेन ये आसीत नाम ये प्रलयस्य प्रतिसंचर नाम प्रलयस्य पूर्वं प्राक् नीरसम् आसीत्। महावातेन संशुद्धं नीरसं कथं बहु अनावृष्टिर्भवति बहु एक संवत्सर 12 सहस्र कतिचित् कालपर्यन्तं तत्र अनावृष्टिर्भवति तेन महावातेन शुष्यते शुष्कं भवति और शुष्क गोमयपिण्डवत् शुष्कं भवति कालाग्निरुद्रेण कालाग्निना महाग्नि अत्र कालाग्निपर्यायः कालाग्निना संदग्धं संदह्यते भस्मीभूतम् आशैलादातृणाच्चैव यथा यदा भूमौ समुन्नतं मानवेषु लयं यान्ति तदा मानवाः मनुष्ये मानवाः मनोः अपत्यं पुमान् मानवः महावातेन शैलाच्च तृणाच्चैव पर्वतादीनि तृण कासु इत्यादि वनस्पतयः यदा भूमौ समुन्नतं मानवेषु लयं यान्ति तदा मानवाः मानवेषु एव लयं यान्ति मनुष्ये एव लयं यान्ति मानवास्ते 400। एवं चेतनवर्गे तु मनुष्वेव लयं गते मानवाः अर्थात 400 इति मानवाः मन्वन्तराधिपतयः ते मानवाः तेषु एव लयं यान्ति। एवं चेतनवर्गे तु मनुष्वेव लयं गते मिथुनान्येव 4 मनूनां केवलानि तु कूर्मपृष्ठसमानायां भुवि तिष्ठन्ति वै मुने। तो केवलं मनूनां 4 मिथुनानि यथा मनुः तस्य शतरूपा भवति इदानीं यत् मनुः का वैवस्वतः तो अस्य भार्यायाः किं नाम शतरूपा देव 4 एव सावर्णी ब्रह्म सावर्णी रुद्र सावर्णी विष्णु सावर्णी एवं सावर्णी एवं भविता मनवः। तो येषां मनूनां केवलं 4 एव मिथुनानि अवशिष्टानि भवन्ति प्रलयकाले प्रतिसञ्चरे कूर्मपृष्ठसमानायां भूमि यदा कूर्मपृष्ठसमः भूमिः कूर्मपृष्ठं शुष्कं भवति तत्र किमपि लोम इत्यादीनि न भवन्ति तद्वदेव तत्र समुन्नतायां भूमौ भुवि तिष्ठन्ति वै मुने। ते 4 मिथुनानि केवलानि 4 एव मिथुनानि अवशिष्टानि। पृथिव्या अप्सु लयः तो एतावता पृथ्वी इत्यस्य लयः प्रोक्तम्। सर्वस्य पृथिव्यां लयः तो पृथ्वी को याति नारायणस्य संकल्पादव्याहत सुदर्शनात् भूमिर्गन्धात्मकं सारं ग्रसन्त्यापस्तदा मुने। अव्याहत सुदर्शन एव भगवतः नारायणस्य संकल्पः इति पुरा अव्याहत संकल्पः पुरा मीमांसितम्। तस्य बलात् तस्य संकल्पात् भूमिर्गन्धात्मकं सारम् आपः ग्रसन्ति आपः ग्रसन्ति भूमेः केवलं गन्धमात्रा अवशिष्यते। गन्धमात्रावशिष्टायाः भूमेः गन्धात्मकं सारम् आपः ग्रसति। आत्तगन्धा यदा भूमिरम्भसा कारणात्मना अतिभूय तदा पृथिवीं मनवोऽप्सु व्यवस्थिताः। तो एतावता यदानीं भूमिः अम्भसा यदानीं
कारणात्मना अंभसा भूमिः अंभसा यदानीं भूमेः गन्धतन्मात्रा आदीयते ग्रस्यते तदानीम् अतिभूय तदा पृथिवीं मनवो अप्सु व्यवस्थिता। ये चत्वार मिथुनान्येव चत्वारि यथा श्रीमद्भागवतस्य कस्मिन् सप्तमे स्कन्धे वर्तते न श्रीमद्भागवतस्य उत्तरार्धे वर्तते मत्स्यावतारे द्रविडेश्वरः एकः भवति सप्तर्षयश्च भवन्ति ते सर्वे अस्य तस्य रैवत कः भवति तस्य द्रविडेश्वरस्य नाम किमस्ति? नाम सत्यजित् द्रविडेश्वरः यः मत्स्यावतारे यः भावी भविष्य विष्णुपुराण रीत्या तो मनुरेव तावत् और अस्मात् पाञ्चरात्रागमे अहिर्बुद्ध संहितां मते चत्वारि मिथुनानि एव अवशिष्टानि भवन्ति। यदानीं गन्धधर्मात्रा अप्सु प्रविलीयते यत् अद्भिः यदानीं पृथिव्याः गन्धतन्मात्रा ग्रस्यते तदानीं मनवः पृथ्वीम् अतिभूय अप्सु व्यवस्थिताः। तर्हि एव वेदे प्रोक्तं योऽप्सु नावं प्रतिष्ठितं वेद प्रत्येव तिष्ठति। अप्सु ये नावं नाम नव तत्र एक नौका अपि भवति तस्मिन् संवत्सरे। ये अस्य कस्यचित् अन्य संवत्सरस्य प्रसङ्गः अत्र भवति। तेन चत्वारि मिथुनानि पृथिव्याम् अप्सु व्यवस्थिताः भवन्ति। भूमिस्त्वात्तरसा शश्वत् जहाति व्यक्तिनामनि प्रभवन्त्याप एतर्हि जगदेतच्चराचरम्। तो सर्वं पृथिवी केवलं भूमिस्तु आत्तरसा शश्वत् जहाति व्यक्तिनामनि। तस्य भूमिनाम किमपि तत्र नावशिष्यते। भूमिः जहाति व्यक्तिनामनि। भूमिः तदानीम् अव्यक्ता भवति। व्यक्तिनामनि तत्र जहाति व्यक्तिनामं जहाति व्यक्तिनाम जहाति और केवलं एकरसाकारेण जलमग्ना भवति। प्रभवन्त्याप एतर्हि जगदेतच्चराचरम्। सर्वं चराचरं जगत् अप्सु लीनाः भवन्ति अप्सु एव तिष्ठन्ति। एवं पृथिव्याः अप्सुलयः सम्पूर्णस्य भूतसमुदायस्य शैलतृण इत्यादीनां मानवानां सर्वेषां पृथिव्याः अप्सुलयः जले लयः। श्रीचरण सत्यव्रतः सत्यव्रत इति नाम। कालान् तत्र सत्यव्रतः तत्र त्वामहं देववरं वरेण्यं प्रपद्येऽहं प्रतिबोधनाय छिन्ध्यर्धदीपैर्भगवन्वचो विग्रन्थीन् हृदयान् विवृणुस्वमूकः। सत्यव्रतः भगवन्तं मत्स्यं स्तौति। मत्स्यं स्तौति। मत्स्यरूपिणं भगवन्तं विष्णुं स्तौति। तस्य किं स्थितिः? देववरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय तं त्वामहं देववरं वरेण्यं देवदेवं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय छिन्ध्यर्धदीपैर्भगवन्वचोभिः ग्रन्थीन् हृदयान् विवृणुस्वमूकः। एतावता पृथिव्याः अप्सुलयः इति मीमांसितम्। अपां तेजसिलयः यथा यतो तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः इति क्रमः सृष्टिक्रमः सञ्चरक्रमः सर्गक्रमः प्रतिसञ्चरक्रमः संहारक्रमे सम्पूर्णं पृथिव्यां लयं गच्छति प्रविलीयते। पृथिवी च जले जलं च तेजसि
लीना भवति। तो ये चत्वारः एव मनवः, ये चत्वारि मिथुनानि, मिथुनानि एव चत्वारि मनूनां केवलानि तु मनोः शतरूपा इत्यादिवत् एतेषां चतुर्णां विष्णुपुराणेऽपि मनुः एव तावत् भवति। यस्य भूतसम्प्लवस्य भौतप्रलयस्य शेषित्वं मनुरेव तावत् भवति। तत्र द्रविडेश्वरः और सप्तऋषयः श्रीमद्भागवतरीत्या अनेन विष्णुपुराण मतं स्वीकृतम्। संकल्पादेव पूर्वस्मात् सुदर्शनमयाद हरेः अपाम् अपि रसं सारं ज्योतिर्ग्रसति कारणम्। पुरा यत् प्रोक्तम् अव्याहत संकल्प रूप भगवतः नारायणस्य अव्याहत संकल्प रूप सुदर्शनात् अपामपि रसं सारं ज्योतिर्ग्रसति कारणम्। तस्य प्रभवेन तस्यैव संकल्पेन ज्योतिः अपामपि सारम् अपां सारं रसं भवति। अपां सारं रसं भवति, जलस्य रसं तत् रसं ज्योतिः अर्थात अग्नितत्वं गृह्णाति, ग्रसति। ग्रसनं मात्र आत्मसात्करणम्। अतिभूय तदापस्तु मनवो ज्योतिषि स्थिताः। तदानीं पुरा ते मनो चत्वारि मिथुनानि, मनूनां चत्वारि मिथुनानि आसन्। ते तदा तस्मिन् दशायां पुरा भूमौ इति तु स्पष्टं, पृथ्वी मत्स्यस्य भगवतः शृङ्गेण पृथ्वी उद्रियते तेन एका नौका निबध्यते। तस्मिन् नौकायां द्रविडेश्वरः वा मनुः वा ये तत् सप्तर्षयः भाविसृष्टेः बीजभूतं यत्किमपि वर्तते तत्सर्वं तस्मिन् नौकायां सन्निहितं भवति। किन्तु ततः परं भागवते न मीमांसितं, विष्णुपुराणेऽपि न मीमांसितम्। अत्र अपां सारं ज्योतिः, यदानीं ज्योतिः अपां सारं रसं ग्रसति तदानीं मनवः आपम् अपतत्वम् अतिभूय अतीत्य ते ज्योतिषि तिष्ठन्ति। ज्योतिष्तत्वे ज्योतिषि मनवः चत्वारः मनवः स मिथुनाः मनोः और ते मनोः भार्या च ज्योतिषि स्थिताः। ज्योतिषतत्वे अग्नितत्वे तिष्ठन्ति। अपश्चात्तरसा शश्वज्जहति व्यक्तिनामनि दीप्यमान एतर्हि ज्योतिरेव जगद्मुने। ये आपो ज्योतिरसोऽमृत आपश्च आत्तरसाः, यदानीं आपः स्वव्यक्तिं परित्यजति, आपः नाम किमपि नावशिष्यते, तदनन्तरं केवलं ज्योतिरेव देदीप्यमान ज्योतिमात्रम् अवशिष्यते। तेजसो वायौ लयः, तेजस्तत्वं क्व प्रविलीयते वायुतत्वे। संकल्पचोदितो विष्णोर्वायुः कारणसंज्ञितः ज्योतिषोऽप्यान्तरं ग्रसति तद्ध्रुवम्। संकल्पचोदितः पुरा यत् भगवतः नारायणस्य संकल्पः कः खलु सुदर्शनः। तेन सुदर्शनेन चोदितः प्रेरितः विष्णोः कारणनामधेयः वायुः ज्योतिषो अपि अंतरं रूपं सारं ग्रसति तद्ध्रुवम्। ज्योतिषः अंतरं रूपं यद्भवति तेज इत्यादिकं तेजस्तत्वं रूपं, यथा अपां सारं रसं तद्वद् ज्योतिषः सारं रूपं तं च ग्रसति। संकल्पचोदिता विष्णोर्मनवोऽपि तथा मुनेः अतिभूयाखिलं ज्योतिर्वायुमेव श्रयते। तो ते मनवः क्व यान्ति? चत्वारि मिथुनाः, चत्वारि मनवः मिथुनानि, चत्वारि मनोः मिथुनानि, मानवमिथुनानि ते ज्योतिष्तत्वम् अतीत्य
और अप प्राणे वायुतत्वे तिष्ठन्ति श्रयन्ति वायुतत्वम् आश्रयन्ति आत्मरूपं तदा ज्योतिर्जहाति व्यक्तिनामनि वायोर्दोधूयमानस्तु जगदेतच्चराचरम्। तो दोधूय वायु इत्यनेन वायोः यद्भवति कार्यं चलन वलन धावन आकुंचन प्रसारण उत्क्षेपण अपक्षेपण इत्यादीनि तत्सर्वं जगदेतच्चराचरं वायोः दोधूयमानः सृष्टि दशायां व्याप्ति दशायां और स्वमहिम्नि अपि वायुः यथावतेव तस्मिन् नभो मातरिश्वा दधाति। वायुः आकाश अभ्यन्तरे वायुः यथावत् तस्य चलन वलन धावन इत्यादिकं यथावत् भवन्ति। तं वायुतत्त्वम् आश्रित्य मनवः तदानीं वायुतत्त्वं समाश्रयन्ते। स्पष्टम्? ततः कारणम् आकाशं विष्णोः संकल्पचोदितं सारं ग्रसति संस्पर्शं कारणं वैनभस्वतः। तदनन्तरं ये सर्वत्र भगवतः नारायणस्य संकल्परूप सुदर्शनस्य एव तावत् प्रेरकत्वं वर्तते। विष्णोः संकल्पेन प्रेरिताः भगवान् किं करोति सारं अन्यथा वायु इत्यादीनां तत्र जडत्वात् स्वयं किमपि कर्तुं सामर्थ्यं नास्ति। संस्पर्शं वायोः स्पर्शस्तनमात्रा स्पर्शगुणम् आकाशः ग्रसति आकाशे प्रविलीयते। तो गुणे प्रविलीने गुणे तत् गुणिः गुणिनः अपि प्रविलापनं भवति। सुदर्शने रिता विष्णोर्मनवोऽपि महामुने सुदर्शनेन प्रेरितः ये मनुमिथुनानि अपि नभसि एव अवतिष्ठन्ते व्यतिभूय समीरणम् अतीत्य व्यतिभूय तम् उल्लङ्घ्य समीरणात् परं पारं गत्वा तेऽपि नभसि एव अवतिष्ठन्ते। नभसि आकाशे आत्तस्पर्शस्तदा वायुर्जहाति व्यक्तिनामनि भृशं शब्दायमानं तद् वियद् विश्वं चराचरम्। तो यदानीम् आकाशः तस्मात् व्यक्ति आकाशः यदानीं वायोः गुणं स्पर्शम् आयच्छति ग्रसति तदानीं भृशं शब्दायमानं तदाकाशब्दैकगुणो आकाशः बहु शब्दायमानः आकाशः तद् वियद् विश्वं चराचरं संपूर्णं चराचरं विश्वं केवलम् शून्याकारतया अवतिष्ठते। इदानीम् आकाशः क्व गच्छति? ये प्रक्रिया अस्य मेडिटेशन् भवति। अस्य यदि कश्चित् केनचित् जीवन्मुक्तेन महात्मना स्वग्रन्थे लिखितं यदि अस्य वैयासिक्य लय प्रक्रिया अपि समानम् एव भवति। महाभारते वैयासिक्य लय प्रक्रिया अत्र तस्यैव विस्तरः अत्र वर्तते। महाभारते अनुस्मृति इत्यस्मिन् भवता अनुस्मृति अधीयते पठ्यते? अनुस्मृतिः अनुस्मृतिः पृथ्वी यातु मे घ्राणं यातु मे रसनजनं रूपं हुताशने यातु स्पर्शं मे यातु मारुते स्पर्शं च शब्दमाकाशमभ्येतु। एवं तत्र यत् संक्षेपेण वर्तते महाभारते तस्य अस्मिन् विस्तरः वर्तते। वायु आकाशे लयः एतावता तु स्पष्टं जातं। श्रीचरणाः तत्र पृथ्वी तत्त्वं जलतत्त्वं लीयमानत्वात् तेजस्तत्त्वं आकाशतत्त्वं वायुस्तत्त्वम् आकाशतत्त्वं त्रयाणां संहृत्य जीवितुं शक्यते वा जीवन्मुक्ताः विना भोजनादि ग्रहणेन वा
इति तत्र यथा जीवन्मुक्ताः तु जीवन्मुक्ताः भोजनं न इच्छन्ति। भोजनस्य न इच्छति। गीतायां लिखितं न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। सर्वभूतेषु पृथिवी तत्त्वं मापि स्यात्, प्रलयं गच्छतु, तस्य गन्धतन्मात्रायाः प्रतीतिः नापि भूयात्, तेजस्तत्त्वं नापि स्यात्, तस्य रसतन्मात्रा विलयं प्रयातु, आकाशतत्त्वमपि न स्यात्, तेजस्तत्त्वमपि न स्यात्, रूपं विनापि जीवन्मुक्ताः सुखं स्थिताः। जीवन्मुक्ता नाम परमात्मभावं गताः। परमात्मभावं गताः तो रसतत्त्वं भोजनं रसमेव तावत् भवति। रसं विनापि और वायोः स्पर्शं विनापि ते सुखं जीवितुं नाम अत्र जीवनं तेषां यतोहि ते तु स्वकीये नित्यशुद्धबुद्धमुक्तस्वरूपेण ऐक्यं प्राप्ताः। तो केवलं लोकदृष्ट्या तेषां शरीरयात्रा सिद्ध्यति न वा इति भवताम् अभिप्रेतम्। येषु असत्सु पृथिवी तेज वायु आकाशादिषु सत्सु असत्सु तेषां शरीरस्य का गतिर्भवति इति यत् प्रोक्तं तदत्र प्रासंगिकं नास्ति। आरब्धं तुष्यति वपुः, येन प्रारब्धेन शरीरं निर्मितं, प्रारब्धवशात् संघातं वा निर्मितं कर्मणा तेनैव शरीरस्य निर्वाहः भवति मुक्त प्रसंगे, जीवन मुक्त प्रसंगे। अन्येभ्यस्तु ऋतामृताभ्यां जीवेत इत्यादि रीत्या कर्षणादिभिः वणिगुरीत्या यत्किमपि कुर्वतां कुटुम्बभरणा यत्किमपि क्रियते जीविका अर्ज्यते, किन्तु ये जीवन मुक्ताः सन्ति ते देहादिविधौ यत्किमपि व्यापारः भवति तं न इच्छन्ति। अत्र वायु तेजसे ये भवान् भीतः अस्य क्रियते शयनकाले, शयनात् पूर्वं चिन्तनं क्रियते। पृथ्वी जले जलं तेजे तेजसी तेजः वायौ वायुराकाशे आकाश अहंकारे अहंकारः बुद्धे बुद्धौ बुद्धिः तमसि एवं इन्द्रियाणां तत्र सात्विक राजस अहंकारस्य सात्विक राजस तामस त्रिविधस्य अहंकारस्य महत्तत्वे महत्तत्वस्य अव्यक्ते अव्यक्तस्य परमात्मनि लयः भवति। तो एवं किञ्चित् कालम् अस्य चिन्तनं कृत्वा शयनं क्रियते। प्रत्यहम् एवं कृते सति स्वतः एव प्रातिभं ज्ञानं जायते। तो श्वः भूते इदानीं निद्रातः व्युत्थितः तदानीम् एवं क्रमेण तदानीं भवति आत्मना आकाशः सम्भूता आकाशात् वायु वायोर् अग्निः अग्निरापः पृथ्व्या औषधयः औषधिभ्यो अन्नम् अन्नात् पुरुष एतावत् पश्चात् सृष्टिक्रमः अनुसन्धीयते। एवं कुर्वतां यदि शयनकाले लयप्रक्रिया चिन्त्यते और यदानीं व्युत्थानकाले यदानीं सृष्टिप्रक्रिया चिन्त्यते सृष्टिप्रक्रियायाः चिन्तनं क्रियते तदानीं किञ्चिदेव दिवसैः जनः जीवन्मुक्तः भवति। तो आकाशस्य वायुराकाशे लयः भृशं शब्दायमानं यत् प्रोक्तं तत्र शब्दैकगुण आकाशस्य शब्दगुण इति विपेक्षया प्रोक्तम्। आकाशस्य अहंकारे लयः क्रियाशक्तिरितो विष्णोरहंकारोऽभिमानवान् सारङ्ग्रसति शब्दाख्यं कारणं नवसो मुने तयैव प्रेरिता विष्णोरतिभूय वियत्पदम् अहंकारेव तिष्ठन्ते मनवो भगवन्मयाः आत्मशब्दं वियत्तच्च जहाति व्यक्तिनामनि अहमित्येव तद्विश्वम् अहंकारात्मकं मुने। आकाशस्य आकाशः स्वकीयं शब्दरूपं गुणं विहाय अर्थात शब्दरूपं गुणं अहंकारः ग्रसति। तो स अहंकारः क्रियाशक्तिः विष्णुः क्रियाशक्त्या प्रेरितः विष्णुरेव अहंकारः अभिमानवान् भवति। एते साधारण पंचीकरण प्रक्रियासु तु अहंकारस्य अधिष्ठाता भवति संकर्षणः।
तो अहंकार अभिमानवान स विष्णुरेव क्रियाशक्तिया प्रेरितः विष्णुरेव अहंकारः भवति। स अहंकारः किं करोति? नभसः आकाशस्य शब्दाख्यं गुणं ग्रसति आयच्छति यद्वा स्वस्मिन् प्रविलापयति आत्मसात् करोति तयैव प्रेरिता विष्णोरतिभूय वियत्पदम् अहंकारेव तिष्ठन्ते मनवो भगवन्मया। ये भगवन्मया यह मनुमिथुनं चत्वारि मनुमिथुनं यद् भवति पुरा प्रोक्तं ते अहंकारे अवतिष्ठन्ते। वियत्पदं परित्यज्य ते अहंकारे अहंकारम् आश्रयन्ति। आत्मशब्दं वियत्तच्च जहाति व्यक्तिनामनि अहमित्येव तद्विश्वम् अहंकारात्मकं मुने। तो शब्दं यदानीं वियत् आकाशः तस्य स्वकीयं गुणं शब्दगुणं जहाति व्यक्तिनामनि, अर्थात ये हिन्द्यां व्यक्तिनामनि इत्यस्य कीदृशः अर्थः भवति? आत्मशब्दम् 28तमः आत्मशब्दं वियति तच्च जहाति व्यक्तिनामनि। ठीक है, इस प्रकार व्यक्ति भेदः बुद्धि भेद व्यक्ति हिन्द्यामेकं कृष्णन् महाभागाः नाम पार्श्वे अस्य हिंदी अनुवादः अपि वर्तते। जी जी स्वयं आत्मशब्दं वियत्तच्च तच्च जहाति। तत्र तदनंतर बुद्धि के कारण अव्यय तमोगुण ने बुद्धि के सारभूत अध्यवसाय को ग्रस लिया। ये महामुने तब सुदर्शन की प्रेरणा प्राप्त कर मनुगणों ने भी तम में अपनी स्थिति को ये तो अग्रे वर्तते। पंचविंशतितमे व्यक्ति नामनि जहाति व्यक्ति नामनि, अर्थात व्यक्तिं जहाति अव्यक्तं भवति इत्येव अस्य अर्थः। तब अष्ट सुदर्शने विषुभूय अथवा अहंकृतिं स्वामी पदः अत्र व्यक्ति नाम च नाम रूपात्मक व्यक्ति इति पदेन रूपम नाम पदेन विधानम अतः वयमपि नाम रूपम जहाति रूपात्मकं वायुः जहाति नाम रूपात्। अत्र अर्थः एवं अस्य पदसंगति एवं भविष्यति। जी जी भगवन्मया मनवः अहंकारे अवतिष्ठन्ते। जी व्यक्ति नाम वियत आत्मशब्दं वियत तच्च व्यक्ति नामनि जहाति। जी जी अहमित्येव तद विश्वम अहंकारात्मकं मुने। एवं नाम रूपाभ्यां विनिर्मुक्तः आकाशः जी जी अहंकारतया अहमित्येव तद विश्वम विश्वाहंकृति रूपेण अहंकारात्मकतया एव तत्र अवस्थानं भवति मनूनां मनवः। ये चत्वारि मनुमिथुनानाम् अत्र प्रसंगः। अहंकारस्य बुद्धौ लयः। अच्छा, व्यक्ति ही रूपम और नाम नाम अभिधानम अभिधानम। जी जी अहंकारस्य बुद्धौ लयः अभिमानात्मकं सारम् अहंकारस्य कारणं सुदर्शनेरिता विष्णोर्बुद्धिर्ग्रसति वै मुने। सुदर्शनेरिता विष्णोरतिभूयत्वहंकृतिं बुद्धौ एवावतिष्ठन्ते मनवो अष्टौ महामुने। आत्ताभिमानो अहंकारो जहाति व्यक्तिनामनि बुद्धेरेव येदमखिलं बुद्धिरेव इदमखिलं व्यवसायवती मुने। अहंकारस्य बुद्धौ लयः भवति। अभिमानात्मकं सारम् अहंकारस्य कारणम् अभिमानात्मकं सारं स च अहंकारः सुदर्शनेन ईरिता सुदर्शनेन प्रेरितः अहंकारः बुद्धिः प्रेरिता बुद्धिः तम अहंकारं ग्रसति। तो सुदर्शनेन ईरिता अहंकृतिं विष्णोः सुदर्शनेन प्रेरिताः अहंकृतिः बुद्धौ अवतिष्ठति। यदानीम् अहंकृतिः बुद्धौ बुद्ध्या वा ग्रस्यते तदानीम् अष्टौ मनवः बुद्धौ एव अवतिष्ठन्ते।
अष्टौ मनवः चत्वारि मिथुनानि अष्टौ विव अच्छा अष्टौ मनूनाम् अष्टकम् अत्र मन्ये मनूनाम् अष्टकम् अत्र अभिप्रेतमस्ति मिथुनम् इत्यनेन यथा मनुः शतरूपा इत्यादि मिथुनं नास्ति यहाँ पर हे महामुनि सुदर्शन की प्रेरणा प्राप्त करके आठों गुण भी अहंकार को छोड़कर बुद्धि में निवास करने लगे बुद्धौ अवतिष्ठति आत्ताभिमानो अहंकारो जहाति व्यक्तिनामिनि तदनन्तरम् अहंकारः यदानीं बुद्धि इत्यनेन तस्य अहंकृतिः ग्रस्यते तदानीम् अहंकारः नामरूपाभ्यां विनिर्मुक्तः अहंकारः बुद्धिरेव इदमखिलं व्यवसायवती मुने अखिल व्यवसायवती बुद्धिः निश्चयात्मिका बुद्धिः एव तावत् सर्वात्मभावेन तिष्ठति ते बुद्धिरेव एका अवशिष्यते तत्र कश्चित् भावान्तरः नास्ति यस्य आत्मना बुद्धिः तिष्ठेत बुद्धिरेव अखिलं व्यवसायवती बुद्धिरेव एका बुद्धिरेव तावत् तिष्ठति बुद्धेस्तमसि लयः सारमध्यवसायाख्यं बुद्धे कारणमव्ययम् सा बुद्धि तस्याः बुद्धेः अपि कारणम् अव्ययं भवति अव्याकृतम् और या अध्यवसायाख्यं बुद्धेः कारणम् अव्ययं सुदर्शनेरितं विष्णोः तमसो ग्रसति कारणं विष्णोः सुदर्शनेन ईरितं बुद्धिः तमः बुद्धिं ग्रसति सुदर्शनेरिता विष्णोर्मनवोऽपि महामुने अतिभूय तदा बुद्धिं तमस्यैव स्थिताः स्थितिं तो तदानीं बुद्धिं परित्यज्य ते मनवः अष्ट मनोः यद्वा मनूनां मिथुनानि ते सर्वे तमसि एव तिष्ठन्ति तत्र मनुः इत्यनेन कश्चित् व्यक्तिविशेषः यत्र नाभिप्रेतं यतो हि पञ्चभूतादिभ्यः एभ्यः अतीताः येषां या स्थितिः प्रोक्ता अनेन इत्येव सूच्यते तत् स भगवान् सृष्ट्वेदं जगत् तस्य च स्थितिं चिकीर्षुः मरीच्यादीन् सृष्ट्वा अग्रे प्रजापतीन् तो यथा ये सर्गादौ ये समुत्पन्नाः ते प्रलयस्य अन्तेऽपि ते यथावत् तिष्ठन्ति तर्हि वै तेषां पञ्चभूतादि अतीतत्वम् अहङ्कारस्य परतरत्वं बुद्धेः परतरत्वम् इत्यादिकम् अत्र प्रतिपादितम् अतिभूय तदा बुद्धिं तमस्यैव श्रिताः स्थितिम् आसीदिदं तमोभूतम् अप्रज्ञातमलक्षणम् तो अत्र भवतां ये नासदीय सूक्तं यदासीत् तस्य प्रसंगः इदं तमोभूतम् अप्रज्ञातम् अलक्षणम् अप्रतर्क्यम् अविज्ञेयं पुरा एवम् आसीत् असंस्तब्धं गुरुमोहनं तम एव पूर्वम् आसीत् नासदीय सूक्ते किं तस्य प्रथमः मन्त्रः किमस्ति नासदासीत् नो सदादि तदानीं तो सर्वं तमसा एव तम एव पुरा आसीत् तमयो पुरा तद्भ्यः विलक्षणं तमः आसीत् आसीदिदं तमोभूतम् अप्रज्ञातमलक्षणम् अप्रतर्क्यमविज्ञेयं संस्तब्धं गुरुमोहनं तमः पूर्वम् आसीत् इन्द्रियाणां भूतैः सह तत्तत्कारणेषु लयः तो एतावता तो अस्य बुद्धिपर्यन्तं लयप्रक्रिया व्याख्याता तदनन्तरम् इन्द्रियाणां का गतिर्भवति घ्राणं जिह्वा च चक्षुश्च त्वक् श्रोत्रं च पञ्चमं पायुपस्थं तदा पादौ हस्तौ वाक् चैव पञ्चमी द्वयोः पञ्चकयोर्द्वन्द्वं घ्राणपायवादिकं क्रमात् महीजलादिभिर्हेतोलीयमाने स्वगैः स्वगैः समं विलयमायाति सह घ्राणादिवृत्तिभिः मनोऽहङ्कार इत्येतत् सवृत्तिकरणद्वयम् अहंकारे लयं याति बुद्धौ बोधनमिन्द्रियं तम ये वेदमखिलम् इदानीम् अवतिष्ठते बुद्ध्यादीनि घ्राण जिह्वा चक्षु श्रोत्र त्वक् इत्यादीनां स्वे स्वे कारणे लयं भवति तद्वत्
वाक्पाणिपादोपस्थपायोः इत्यादीनामपि तत्तत् पंचमहाभूत पंचकयोर्द्वन्द्वं ग्रहणपायवादिकं क्रमात् महीजलादिभिर्हेतौः लीयमाने स्वके स्वके समं विलयमायाति सह ग्रहणादिवृत्तिभिः मनोहंकार इत्येतत् सवृत्तिः करणद्वयम्। तो मनोहंकार इत्यादीनामपि इत्यादिषु लयं भवति और घ्राणादिवृत्तयः मनोहंकार इत्यपि सवृत्तिः वृत्तीनां सह करणद्वये अहंकार्ये लयं यान्ति। बुद्धौ बोधनमिन्द्रियां बुद्धौ अहंकारश्च बुद्धौ लयं याति और अहंकार बुद्धि ही एव तम एव इदमखिलम् इदानीम् अवतिष्ठति। इदानीम् तदानीम् इति वा इति स्थाने इदानीं तस्मिन् दशायां तम एव एक तम एव सर्वं यत्किमपि पुरा जगदाकारेण परिणतम् आसीत् तत् केवलं तम इति रूपेण एव अवतिष्ठते। तमो रजसि लयः तमसो रजसि लयः स्थितिशक्तिर्हि या चास्य तमसो गुरुतामयी रजो ग्रसति तां शश्वतीच्छरे ईश्वरेच्छा प्रचोदितम्। एतावता तमसः रजोगुणे लयः भवति। अत्र तम इति पदेन अहंकार उत्तरवर्ती त्रिविधम् अहंकारः यद्भवति तस्य प्रसंगः। अच्छा, तमसो रजसि लयः, ये तमः तमोगुणस्य अत्र तमोगुणः गुणत्रयेषु यत् तमः रजः सत्वम् इति गुणत्रयं भवति तस्य अत्र प्रसंगः वर्तते। यद् वैशेषिकादिषु तमः यत् कश्चित् भावपदार्थः मन्यते वैशेषिकदर्शने अभावपदार्थः अभावः तमः पदार्थः इति न मन्यते स्वामी पदा मीमांसकैः मन्यते। अच्छा, वैशेषिकैः तेजसः अभाव एव अभावे अंतर्भावः। तमसो रजसि लयः स्थितिशक्तिर्हि या चास्य तमसो गुरुतामयी रजो ग्रसित तां शश्वत ईश्वरेच्छा प्रचोदितम्। गुरुतामयी तमसः या शक्तिः स्थितिशक्तिर्भवति सा स्थितिशक्तिः रजोगुणेन ग्रस्यते। शश्वत कथं ग्रस्यते? ईश्वरेच्छा रूप भगवतः नारायणस्य परब्रह्मणः इच्छा रूप सुदर्शनेन प्रेरितः प्रचोदितः रजोगुणेन तमः ग्रस्यते। इच्छया प्रेरिता विष्णोर्मनवोऽपि महामुने रजस्येवावतिष्ठन्ते व्यतिभूय तमो गतिम्। मनवोऽपि ये पुरा बुद्धौ स्थिताः आसन्, बुद्धिम् आश्रित्य स्थिताः, ते मनवः इच्छया प्रेरिता, ते विष्णोरिच्छया प्रेरिता मनवोऽपि हे महामुनि हे नारद रजसि एव अवतिष्ठन्ते व्यतिभूय तमो गतिम्। तमोगुणम् अतीत्य ते रजसि अवतिष्ठन्ते। आत्तसारं तमस्तस्तु जहाति व्यक्तिनामनि चलक्रियात्मकं दुःखं रजयेव जगत् तदा। किं रजो रागात्मकं विद्धि तृष्णासंगसमुद्भवं यत् रजोगुणः प्रोक्तं गीतायां। तत्र तमसः यत् सारं भवति तम आदाय अर्थात तस्य नाम रूपाभ्याम अतीतः नामरूपाभ्याम परित्याग पूर्वकं तमः क्व गच्छति? रजसि अवतिष्ठन्ते। जहाति तमः व्यक्तिनामनि जहाति चलन क्रियात्मकं दुःखं रज एव जगत्। तदानीं सर्वं जगत् रजोगुणात्मकं भवति। रजोगुणात्मकं भवति। रज इति नामेकदेशे नामग्रहणम् इत्यादिवत् रज इति रजोगुणः। रजसः सत्त्वे लयः। रजोगुणं क्व याति? सत्त्वगुणे। या सा स्पन्दमयी शक्तिश्चलत्तात्मा रजोमयी।
तो ये चलत्ता या भवति, चलत्ता स्फुरत्ता यद्वा स्पंदाख्या शक्ति सा रजोमयी शक्ति ताम वै सुदर्शनादिष्टम सत्वं ग्रसति कारणम। ताम रजोमयीं सत्ताम रजोमयीं सत्ताम सत्वं ग्रसति। कथम कथम ग्रसति? यतो हि सुदर्शनेन आदिष्टा भगवतः या इच्छा शक्ति वर्तते सुदर्शनम तया तेन आदिष्टा सत्वं ग्रसति। रजस्था मनश्चैव विष्णुसंकल्पचोदिताः अतिभूयः रजः सत्वं विशन्ति विमलं मुने। रजः रजस्था ये मनवः पुरा ये रजसा बुद्धि इत्यादीन बुद्ध्यादीन व्यतिभूय अर्थात बुद्ध्यादीन अतीत्य ये मनवः पुरा बुद्धितत्वे रजसी तमसी स्थिताः आसन् ते इदानीं रजसी तिष्ठन्ति, रजं समाश्रयन्ति। अतिभूय रजसत्वं विशन्ति विमलं मुने आत्मसारं रजस्तत्तु जहाति व्यक्तिनामनि। और लघु प्रकाशमतं सत्वम् इदमासी चराचरम्। तदानीं रजस्य रजोगुणस्य अपि सत्वं यदानीं प्रविलीयते तस्य नाम रूपादिकं विहाय रजः क्वयाति सतो गुणे लयं प्रविलीयते। सत्वस्य काले लयः, काले सतो गुणः काले गच्छति। कालो नाम गुणो विष्णोः सुदर्शन समीरितः सारं प्रज्ञामयं सत्वाद आदत्ते ज्ञान कारणम। विष्णोः सुदर्शनेन प्रेरितः यः गुणः भवति स गुणः विष्णोः काल इति नामधेयः। कालोऽस्मि लोकक्षयकृत प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः। गीतायां प्रोक्तं न वा? प्रोक्तम्। अतिभूय तदा सत्वं मनवः काल संगीताः संश्रिताः काल एव जगत कृष्णम् इदमासीत् तदा मुने आत्मसारं च तत्सत्वं जहाति व्यक्तिनामनि। कालः यदानीं मनवः अष्टौ मनवः कालं संश्रिताः सत्वगुणं संश्रिताः भवन्ति, तत्र यदानीं काले सत्वगुणः काले प्रविलीयते तदानीं ते अष्टौ मनवः क्व तिष्ठन्ति? कालम् आश्रयन्ति। तदनन्तरं ते काल एव जगत् कृष्णम् इदमासीत् तदा मुने। तदानीं तस्मिन् दशायां सम्पूर्णं जगत् काले एव आसीत्, कालात्मकम् एव तावत् आसीत्। आत्मसारं च तत्सत्वं जहाति व्यक्तिनामनि। ततः सारम् आदाय काल एव जगत् कृष्णम् इदमासीत् तदा मुने तदा सत्वं व्यक्ति नाम रूपे विहाय नियति कालः नाम रूपे विहाय नियतौ लयं प्राप्नोति। काली कालगता शक्तिर्या सा शेष प्रकाशिनी नियतिर्नाम सा ताम तत्त्वं ग्रसति ईश्वरचोदिता। कालगता या शक्तिः भवति सा भवति काली, कलयति। कालगता शक्तिर या साशेष प्रकालिनी संपूर्णं कलयति अशेष जगतं प्रकालिनी कलयति कलनात् कालिनी सा नियतिर्नाम तस्य नाम नियतिः भवति। ताम तत्त्वं ग्रसति ईश्वर चोदिता। सा नियतिर्नाम शक्तिः ताम तत्त्वम् ईश्वरेण प्रेरिता ताम तत्त्वं ग्रसति। सुदर्शनेरितास्ते च मनवोष्टौ महामुने अतीत्य कालतत्त्वं ताम नियतिं प्रतिपेदिरे। आत्मसारास्तदा कालो जहाति व्यक्तिदामनि नियतिर्नाम सा विश्वम् इदमासीत् चराचरम्। इदानीं सारमादाय कालः नाम रूपे जहाति तदानीं स तु कालः नियत्यां लयं प्राप्नोति। नियतिर्नाम सा विश्वम् इदमर्थं हे महामुने
नियतिर्नाम व्यक्तिनामनि नियतिर्नाम सा विश्वम् इदमासीत् चराचरम्। कालः नियत्यां नियतौ कालस्य लयः भवति। नियतः किं? नियतौ नियतेः शक्तौ लयः। महाविद्यामयी शक्तिर्नियतिर्या महामुने शक्तिर्नाम तदा तां तु ग्रसति ईश्वर चोदिता। सा ये महाविद्यामयी या शक्ति ही नाम रूपिणी या शक्ति भवति ताम ईश्वर चोदिता ईश्वरेण प्रेरिता सा शक्ति ही मनवोपि ईश्वरादिष्टा नियतिं ताम अतीत्य वै नियतिं समाश्रयन्ति नियतिम् अपि अतीत्य शक्तिं मायामयीं विष्णोर्विशन्ति विपुलात्मिकां। ते शक्ति मायामयी शक्तिं विशन्ति। नियतिः शक्तौ प्रविलीयते तदानीं यदानीं नियतिः शक्तौ लीयते तदानीं शक्तिश्च ते मनवः अपि शक्ति इत्यस्मिन् लीना भवन्ति। नियतिश्चात्तसारा सा जहाति व्यक्तिनामनि अथ शक्तिरियं विश्वं जगदासीत् चराचरम्। तो नामरूपे विहाय नियतिः अपि शक्तितत्त्वे शक्ति इत्यस्मिन् प्रविलीयते। शक्तेः कूटस्थपुरुषे लयः। ये पठ्यतां कृष्णन् महाभाग। शक्तिः आचैतन्योन्मिषत्तायाः शक्ते शक्तिः सनातनी सुदर्शनेरितस्तां तु पुरुषो ग्रसति स्वयं। शक्तिः चैतन्यस्य या उन्मिषत्ता भवति चैतन्य उन्मिषत्ता उन्मेष संपादयित्री या शक्तिः उन्मेष क्रियायाः हेतुभूता या शक्तिः भवति उन्मिषत्ता तस्याः शक्तेः सनातनी शक्तेः सा सुदर्शनेन भगवतः परब्रह्मणः नारायणस्वरूपस्य इच्छा और इच्छा क्रियात्मकं या सुदर्शनं भवति सुदर्शनेन प्रेरिता सा शक्तिः पुरुषे प्रविलीयन्ति। पुरुषः तां शक्तिं ग्रसति स्वयं नाम तत्र पुरुष व्यतिरिक्तः अन्यत् शक्तिः एव तावत् तस्य हेतुभूता भवति तस्याः अपि ग्रासकत्वं पुरुषस्य भवति अतएव स्वयम् इति प्रोक्तं। केनचित् अन्येन अनन्तरितः अतीत्य मनवः शक्तिं तं विशन्ति ईश्वरेरिताः आत्मसारा तदा शक्तिर्जहाति व्यक्तिनामनि। ते मनवः अष्टौ मनवः शक्तितत्त्वे ये पुरा शक्तितत्त्वे स्थिता शक्तौ स्थिताः आसन् ते तां शक्तिम् अतीत्य विशन्ति ईश्वरेरिता ईश्वरेण ईरिताः ते अतीत्य मनव आत्मसारा तदा शक्तिर्जहाति व्यक्तिनामनि तदानीं सा शक्तिः व्यक्ति कूटस्थपुरुषे ईश्वरे प्रविलीयन्ते। व्यक्तिनामनि सर्वात्मा सर्वतः शक्तिः पुरुषः सर्वतोमुखः सर्वज्ञः सर्वगः सर्वमावृत्य तिष्ठति। कीदृशे पुरुषे ये यः तत्र पुरुष सूक्ते यः पुरुषः वर्णितः सर्वात्मा सर्वशक्ति सर्वतः शक्तिः पुरुषः सर्वतोमुखः सर्वज्ञः सर्वगः सर्वमावृत्य तिष्ठति। इत्थम्भूते पुरुषे ते प्रविलीयन्ते के मनवः। मनुनामेष कूटस्थः पुरुषो द्विचतुर्मयः कृत्स्न कर्माधिकारो वै देवदेवस्य वै हरेः। तो कूटस्थः पुरुषः द्विचतुर्मय अष्ट संख्याकाः ये मनवः सन्ति तेषां कृष्णाधिकारो वै देवदेवस्य वै हरेः देवदेवस्य कृष्णकर्माधिकारः मनूनामेव भवति मानवे।
कृष्णकर्माधिक त्रयोदशानां भूम्यादि शक्त्यन्तानां महामुने विलीन स्वस्वकार्याणां काम्यवर्षशतस्थितिः। एक काम्य वर्ष शतस्थिति काम्यम वर्ष शतस्थितिः एक वर्ष शतपर्यन्तं सहस्राब्द शताब्द पर्यन्तं एतेषां विलीन स्वस्वकार्याणां स्वस्वकार्येषु ये पृथ्वीम् आरभ्य और कूटस्थ पुरुष पर्यन्तानां कियत् कालं भवति एक शतवर्ष पर्यन्तम् एतेषां स्थितिर्भवति विलीनावस्थायाम् अव्याकृतावस्थायां। विलीनावस्थायाम् एकशतवर्ष इति एतेषां वर्षमानेन मनुष्याणां न येषामेव वर्षमानेन एकशतवर्षपर्यन्तं स्थितिर्भवति। पुंसस्त्रीणि शतानि स्युस्ततो मनुमयः पुमान् चतुर्धा स्वं विभज्याथ ब्रह्मक्षत्रादिभावतः स्वे स्वे स्थाने निरुद्धस्य मुखबाह्वादिके मुने प्रलीयते क्षणैनैव तप्तायः पिण्डवारिवत् ततोऽसौ भगवान् एकः प्रलीनचिदचिन्मयः शतानि दशषट् चाथ वर्षाणाम् अवतिष्ठते। पुंस त्रीणि शतानि स्युः पुंसः शतत्रयम् अस्य हिंदी किमस्ति पुरुष वर्ग का 300 वर्ष पर्यंत। फिर वो मनुष्य त्रीणि शतानि स्युः ततो मनुमयः पुमान् चतुर्धा स्वं विभज्यात सब मनुमयः पुमान् यतु तदनन्तरं मनुः और पुरुष कूटस्थ पुरुष मनुः इत्यनयोर्भेदः नावशिष्टं न भवति इति पुरा प्रोक्तं। कृष्णाकर्माधिकाराः ये मनूनामेव तावत्। पुंसस्त्रीणि शतानि स्युः ततो मनुमयः पुमान् चतुर्धा स्वं विभज्यात स मनु एव स्वयं स्वात्मानं चतुर्धा विभजति ब्रह्मक्षत्रादिभावतः ब्रह्मक्षत्रवैश्य शूद्र इति भावेन स्वात्मानं चतुर्धा विभजति। थोड़े वो कूटस्थ पुरुषस्य अनिरुद्धे लयः स्वे स्वे स्थाने निरुद्धस्य मुखबाह्वादिके पुने प्रविलीयते क्षणेनैव तप्ताय पिण्डवारिवत् एकस्मिन्नेव क्षणे ते सर्वेपि ये ब्रह्मक्षत्र इत्यादि भेदभावमापन्नः यः पुरुषः ते स्वे स्वे स्थाने मुखबाह्वादिके अनिरुद्धस्य लय प्रक्रियायां शक्ति कूटस्थ पुरुषे कूटस्थ पुरुष अनिरुद्धे अनिरुद्धः प्रद्युम्ने प्रद्युम्नः संकर्षणे संकर्षणः वासुदेवे वासुदेवः स्वयं परब्रह्म एव। शतानि दशषट् चाथ वर्षाणाम् अवतिष्ठति। तो स तु तप्तायः पिण्डवारिवत् यथा ते तस्य प्रलयः कथं भवति स्वे स्वे स्थाने अनिरुद्धस्य स्वे स्वे स्थाने मुखं किं वर्तते मुखं ब्राह्मणस्य मुखमासीत् इत्यादिवत् तत् प्रद्युम्न विषये अस्य पुरुषसूक्तस्य मुद्गलोपनिषद् इति रीत्या यदि अर्थानुसन्धानं क्रियते चेत् तस्य अर्थः स्पष्टतरं भवति। चतुर्व्यूहस्य वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध इति चतुर्व्यूहस्य एव तत्र निरूपणं भवति अग्रिमे। पुरुषैवेदगुं सर्वं यद्भूतेजो उतामृतस्य यदन्नेन एतावानस्य महिमा तो जायांश एतावानस्य महिमा तो जायांश पुरुष इत्यादीनां तया रीत्या भवति। तत्र अनिरुद्धः इव यत्र ब्राह्मणोस्य मुखमासीत् बाहुराजन्यः कृता इति अनिरुद्ध परोऽयं मन्त्रः अनिरुद्धे प्रविलीयते। यत् मनुः यत् स्वयं चतुर्धा विभज्य ब्रह्मक्षत्रादिभेदेन यत् स्थितः तो अस्य भेदः चतुर्विधः भेदः अनिरुद्धे प्रविलीयते। कथं क्षणेनैव कथं तप्तायः पिण्डवारिवत् उष्णं रक्तवर्णं यत् अयपिण्डं भवति लौहपिण्डं तस्मिन् यदि जलविक्षेपः क्रियते तत्क्षणात् एव स वाष्पीभवति। तद्वत् एकस्मिन् एव क्षणे एतेषाम् अनिरुद्धस्य मुखबाह्वादिके
ब्रह्मक्षत्रादिभेदानां तद्वदलयः भवति। ये ब्रह्मक्षत्रादिभेदः कुतस्मादागतः यत् मनुः स्वयं स्वात्मानं चतुर्धा विभजति। ततोऽसौ भगवान् एकः प्रलीनचिदचिन्मयः शतानि दशशतशाथ वर्षाणाम् अवतिष्ठते। तदानीं यदानीं ब्रह्मक्षत्रादिभेदानाम् अपि प्रलयः भवति, तदनन्तरम् एकः भगवान् अनिरुद्धः यद्वा कूटस्थपुरुषः, भगवान् अत्र भगवान् इति पदेन अनिरुद्धस्य एव तावत् ग्रहणं भवति। शतानि दशषट् वर्षाणाम् अवतिष्ठति। शतानि दशषट् ये कति भवन्ति? दशषट् एकशत दशषट् शतं षष्टि षट्सहस्रं षट्सहस्रम् अथवा हिन्द्यां किं लिखितं? 1600 वर्ष 1600 वर्ष 1600पर्यन्तं स भगवान् अनिरुद्धः तिष्ठति। 1600 वर्ष अनिरुद्धस्य प्रद्युम्ने अप्ययः अवस्थाय ततोप्येति प्रद्युम्नमजरं विभुं निरुध्य सर्वचेष्टाः स्वाः तावत् कालं स तिष्ठति। ततोऽपि प्रद्युम्नः अनिरुद्धः अजरं विभुम् अनिरुद्धम् अप्येति। कः? प्रद्युम्नम् अप्येति। कः? अनिरुद्धः। निरुध्य सर्वचेष्टाः स्वाः तावत् कालं स तिष्ठति। तावत् कालं स सर्वान् चेष्टान् निरुध्य तावत् तिष्ठति। प्रद्युम्नः क्व याति? प्रद्युम्नस्य संकर्षणे अप्ययः। ततः प्रद्युम्न संज्ञासौ भगवान् पुष्करेक्षणः अप्येति भगवन्तं तं संकर्षणमनामयम्। अच्छा, ये पुरा यत् अहंकारः प्रोक्तं तत्र संकर्षणः भगवान् नासीत्, तत्र केवलम् अहंकार एव। पंचीकरण प्रक्रियायाम् अहंकारस्य अधिष्ठाता अध्यक्षः संकर्षणं मन्यते। अत्र चतुर्व्यूहान्तर्गतः संकर्षणः पृथग्भूतः। प्रद्युम्नस्य संकर्षणे अप्ययः। ततः प्रद्युम्न संज्ञासौ भगवान् पुष्करेक्षणः अप्येति भगवन्तं तं संकर्षणमनामयम्। सो भगवान् पुष्करेक्षणः अर्थात अनिरुद्धाकृतिः संकर्षणे अप्येति, संकर्षणे लयं प्राप्नोति। कालं तिष्ठति तावन्तं सर्वदेवमयोच्युतः चिदचित् खचितं विश्वं शुद्धाशुद्धमशेषतः। अत्र तिष्ठति तावन्तं, तावत्तैव कालं, यत् 1600 षोडशशतवर्षपरिमितं प्रद्युम्न संकर्षणः अपि तावत् तिष्ठति। सर्वदेवमयोच्युतः चिदचित् खचितं विश्वं, तस्मिन् यत् चिद्रूपम् अचिद्रूपं यस्थावरं जंगमं यद्वा सर्वचित् चैत्यात्मकं सर्वं जगत् तस्मिन् खचितं वर्तते। खचितं तस्मिन् अधिष्ठितं वा, यस्मिन् संपूर्णं चिदचित् रूपं विश्वं खचितं अधिष्ठितं, शुद्ध अशुद्धम अशेषतः, शुद्धम अशुद्धम चिद अचित तत्सर्वं तस्मिन् यत् खचितं भवति। कथं खचितं? तिलकालकवत्, तिलके स्वस्य देहे ज्ञानमयी दधत् उदयास्ताचलावेश देवः संकर्षणो बलः। संपूर्णं जगत् तस्मिन् खचितं अधिष्ठितं भवति। और सर्वदेवमय शुद्ध अशुद्धमशेष तिलकालकवत् स्वस्य देहे ज्ञानमयी दधत्। स्वदेहे तत्सर्वं तिलकवत् अलकवत् वा अलक केशपाशादिवत् स्वस्य देहे ज्ञानमयी दधत् उदयास्त अचलावेश देवः संकर्षणो बलः। बलः शक्तिरूपः देवः संकर्षणः तत्सर्वं ज्ञानमयं, सर्वं स्वज्ञानमये देहे सर्व संपूर्णं विश्वं तिलकवत् अलकवत् च
दधाति दधाति धारयति खट् पंचषष्टितमं पठ्यतां हिन्द्यां। सर्वात्मा सर्वतः शक्तिः पुरुषस् पदम् पुरुष सर्वतोमुखः सर्वज्ञ सर्वग सर्वः सर्वमावृत्य तिष्ठति। तदनंतर सर्वात्मा सर्वतो भावेन शक्तिमान सर्वतोमुख सर्वज्ञ सर्वग सर्व वह पुरुष सब कुछ को अपने में उदस्त कर स्थित रहा। इस प्रकार मनुष्यों का अष्ट संख्यामय कूटस्थ पुरुष ने देवादिदेव विष्णु के संपूर्ण कर्मों का अधिकार प्राप्त कर लिया। मनुनामेष कूटस्थ पुरुषो द्विचतुर्मयः कृष्णकर्माधिकारो वै देवदेवस्य वै हरेः त्रयोदशानां भूम्यादि शक्त्यन्तानां महामुने विलीन स्वस्वकार्याणां काम्यवर्ष शतस्थितिः। अपने अपने कार्यों को अपने कारण में विलीन करने वाले भूमि से लेकर शक्ति पर्यंत भूमि जल तेजो वायु आकाश अहंकार बुद्धि तम रज सत्व काल नियति एवं शक्ति, इस प्रकार 13 संख्या वाले सर्गोपकरण उस कूटस्थ पुरुष में काम्य कूटस्थ पुरुषे लय अपि जाता कूटस्थ पुरुषस्य अनिरुद्धे लय जातः अनिरुद्धस्य प्रद्युम्ने प्रद्युम्नस्य संकर्षणे अप्ययः अस्य पंचषष्टितमः श्लोकः। श्लोके काचित् कश्चित् विभ्रमा जायते। तिलका लगवत् स्वस्य देहे ज्ञानमये दधत् उदयास्ताचला वैष देव संकर्षणो बलः। उदयाचल अस्ताचला रीति हाँ पठ्यताम्। तिलका लगवत् वासुदेव तिलकः स्त्री तिलकस्य कूटस्थपुरुषस्य अनिरुद्धस्य प्रद्युम्नस्य चिदचित् खचितं विश्वं लयः। तिलकस्वस्य देहे ज्ञानमये दधत् उदयास्ताचलवेश देव संकर्षणो बलः। चिदिन्दोर चिदंकस्य कलास्ता अमुधावतः अहीन महरे तद्धि संकर्षमयम्। तिलकवत् तत्र हिंदी। तदनंतर वही बलदेव संकर्षण देव अचित रूप कलंक वाले चित चंद्रमा की उदय से अस्ताचल पर्यंत कला को धारण कर लेते हैं। वही कला संकर्षमय पथवर संकर्षणमय पर तथा श्रेष्ठ उनका एक दिन होता है जिसमें अपनी अपनी आख्या के अनुसार जीवों के अनेक प्रकार के भाव प्रकट होते रहते हैं। जय दिया एतानि शतानि षोडश स्थित्वा वर्षाणाम् अयमच्युतः अप्येति भगवन्तं तं वासुदेवं सनातनम्। एतावता यत्रोक्तं संकर्षणः भगवान् वासुदेवे तावत्कालं 1600 वर्षपरिमितं स्थित्वा तदनन्तरं वासुदेवे लीनः भवति। ना सदासी तदानीं हि नो सदासी तदा मुने भावाभावो विलोप्यान्तर विचित्र विभवोदयौ। तस्मिन् दशायाम् इदानीं वासुदेवे संकर्षणः वासुदेवे लीनः भवति लयं भजते तदानीं सदसद् इत्यादिकं किमपि नासीत्। तस्य पूर्वं पश्चादपि भावाभावो विलोप्यान्तर विचित्र विभवोदयौ अनिर्देश्यं परं ब्रह्म वासुदेवो वसते। एक एव वासुदेवः अनिर्देश्यं परब्रह्म अवतिष्ठते। तदानीम् अन्यत् तद् व्यतिरिक्तम् अन्यत् किमपि न भवति।
इदानीं सङ्कर्षणः भगवान् वासुदेवे प्रविलीयते तदानीं वासुदेव व्यतिरिक्तम् अन्यत् किमपि न भवति स तु तत्र केवलं वासुदेव एव एक एव वासुदेवः तत्र भवति। सा रात्रिस्तत्परं ब्रह्म तदव्यक्तमुदाहृतम् षण्णामयुगानि विज्ञानबलादीनामशेषतः त्रीणि यस्मिन् प्रलीयन्ते यत्तत् सा रात्रि उच्यते। अस्यापि हिंदी पठ्यते। उसी को कोई रात्रि, कोई परब्रह्म और कोई अव्यक्त कहते हैं। इस प्रकार की संपूर्ण विज्ञान बलादिकों के 6 युग बीतते हैं, जिसमें 3 षण्णाम विज्ञान बलादीनामशेषतः विज्ञान बल आदीनाम पठ्यताम्, जिसमें 3 प्रलयावस्था में बीत जाते हैं, उसी को रात्रि कहते हैं। संकर्षण से लेकर माया पर्यंत माया का अभाव था। संकर्षणादि भूम्यन्तम विगतं यतः तदव्यक्तमिति ज्ञेयं समत्वात् सम उच्यते। अर्धं षण्णाम युगानाम् अर्थात् युगत्रयं यावत् प्रलयः तस्य रात्रि इति संज्ञा भवति। संकर्षणादि भूम्यन्तम् अंजनम् आवरणं वासुदेवस्य यत् अंजनं भवति आवारकत्वम् आवरणं भवति तद् यतः विगतं निर्गतम् अतैव तत्र अव्यक्तं तदव्यक्तम् इति ज्ञेयं समत्वात्। तत्र समत्वं नाम सद्वितीयत्वादिराहित्यात् अखण्डैकरसाकारतया वासुदेव एव तावत् तिष्ठति तदानीं तस्य सम इति अवस्था उच्यते। या सा भगवतः शक्तिरहन्ता सर्वभावगा अपृथक्चारिणी सत्ता महानंदमयी परा। इदानीम् अस्मिन् दशायां ये या शक्ति अहंता सर्वभावगा या भगवतः शक्तिर्भवति सा अपृथक्चारिणी भवति। और पुरा या शक्ति तत्र शक्ति मतोर्भेदः यत् प्रोक्तं तत् अन्यत्र तदानीं शक्ति मतोः भेदः भिन्नम् आसीत्। तस्मिन् दशायां शक्तिमता भिन्ना भवति। अस्मिन् यदा संकर्षणादि पृथिव्यन्तानाम् अंजनानाम् उपाधीनां यदानीं विलयः भवति तदानीं भगवतः शक्तिः अहंता सर्वभावगा या शक्तिर्भवति सा अपृथक्चारिणी भवति। सा सत्ता महानंदमयी परा संकर्षणादि भूम्यन्तस्तस्या कोट्यंश ईरितः। तो तस्याः शक्त्याः एक कोटि अंश अर्थात एक तस्य कोटेः एकः अंशः कोटितमः अंशः सहस्रांशः लक्षांशः सहस्रांशः किं अग्रे किं भवति सहस्रांशः सहस्रांशः अयुतांशः लक्षांशः कोट्यंशः। संकर्षणादि भूम्यन्तानां त्रयोदशा कति सन्ति गण्यतां संकर्षणादि भूम्यन्त तस्या 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 संकर्षणः 17मः अंशः। तो ये सर्वे तस्याः पराशक्तेः अहंतारूपिण्याः सर्वभावगायाः अपृथक्चारिण्याः कोट्यंशः सदसद चिदचिद रूपैर्यत्र विश्वं प्रकाशते। तस्मिन् एक कोटितमे अंशे सदसद चिदचिद रूप विश्वं तत्र प्रकाशते। तस्मिन् स्थितं तस्मिन्नुपरिते शश्वत विश्वकोलाहलोद्गमे। तो ये भगवान ईदृशा शान्तः ये शान्ताकारः भुजगशयनं शान्ताकारं भुजगशयनं यत् पाठः वर्तते
तत्र एकस्मिन् कोटितमे शक्तेः कोटितमे अंशे स्थितस्य स्थितेऽपि विश्वेऽपि कोलाहलः भवति। सदसद चिदचिद रूपैर्यत्र विश्वं प्रकाशते तस्मिन्नुपरते शश्वत विश्वकोलाहलोद्गमे विश्वकोलाहलस्य उद्गमः यत्र उपरतिं भजते उपरमति अलक्ष्या कार्यतः शक्तिर्दैवात् किं शक्तिः देवात् विजहति देवाद् विजहति भिदाम् सा अलक्ष्या कार्यतः अलक्ष्या सा शक्तिः देवात् भगवतः विजहति भदां भेदं परित्यज्य तेन अविनाभाव भूता तिष्ठति अभेदभावेन तिष्ठति प्रतिसञ्चरिकां शक्तिं क्रियां सौदर्शनीं स्वकां संघृत्य बिभ्रति तां तु स्थितिं संकल्परूपिणीं सा प्रतिसञ्चरिका शक्तिः सौदर्शनी क्रियां संघृत्य सा शक्तिः संकल्परूपिणीं स्थितिं बिभ्रति तदा तस्मिन् दशायाम् इंधनाभावतो ज्वाला वन्यभावं गता यथा गता यदानीम् इंधनं सर्वम् इंधनं भस्मसात् भवति इंधनं दग्धं जायते तदानीं या ज्वाला इंधनाभावात् वन्यभावं प्राप्नोति तद्वत् वैष्णवी पराशक्ति ब्रह्मभावं प्राप्नोति। नारायण परम ब्रह्म शक्तिर्नारायणी च सा व्यापकावति संश्लेषादेकं तत्त्वमिव स्थितौ। सा नारायणी शक्ति परब्रह्म रूपिणी नारायणस्य व्यापका अतिसंश्लेषात् अतिसंश्लेषा अविनाभाव यस्य विना अन्यस्य यस्य भावः न भवति सा तादृशी तत्त्वमिव स्थितौ संकर्षणोदयो यावत् अह पौरुषम् उन्मिष्यते। तो यदानीं सा शक्तिः भगवता एकतामापन्ना तिष्ठति तावत्तु विश्वकोलाहलस्य उद्गमः न भवति। तदनन्तरं प्रसरदशायाम् अर्थात् सर्ग संचर सृष्टिक्रमे सृष्ट्योन्मेष समये संप्राप्ते संकर्षणस्य प्रवादो उदयः भवति। संकर्षणोदयो यावत् अहः पौरुषम् उच्यते। तत् एकः पौरुषं दिवसं भवति। पौरुषं दिवसं भवति। तावती पौरुषी रात्रिः संघृता अखिल वस्तुका। तावती एक यावत् संकर्षणस्य उदयः भवति तावत् पौरुषं दिनम् और यावत् संकर्षणस्य विलयः तावत् पौरुषी रात्रिर्भवति। ये पौरुषी रात्रिः अनया एवमेव चतुर्युग सहस्रेण विष्णोस्तु घटिका स्मृता विष्णोर अहर ब्रह्माणमुच्यते। अहर ब्रह्माणमुच्यते। पितामह सहस्रेण विष्णोस्तु घटिका स्मृता विष्णोर अयुत संख्यातः कला रौद्रम किं विष्णोरयुत संख्यातः कलांशम रौद्रमुच्यते। कलाया अंश रौद्र कलाया अंश कलांशम रौद्रमुच्यते। रुद्रस्य अर्बुद संख्यातः ब्रह्माक्षर समुद्भव। ते ब्रह्म अक्षर ब्रह्म एव पुरुषः। संकर्षणस्य यावदुदयः भवति संकर्षण मतान्तरे केचित्सु संप्रदायेषु संकर्षण एव मूल प्रकृतिः। या अस्माभिः तंत्रशास्त्रे तंत्रसारादौ कालसंकर्षिणी भगवती या अधीता सा कालसंकर्षिणी एव संकर्षणः। इदानीं भगवान् शेषशय्यायां शेते तदानीं कालं कः प्रवर्तयति। तदानीं भगवान् अनन्तः एव कालस्य कालं प्रेरयति। यदानीं भगवता वित्थान समयः समायाति तदानीं भगवान् किं करोति संकर्षणस्य उदयः भवति।
अस्य पौरुषी रात्रि संगता अखिल वस्तुका इति पांचरात्रे तंत्र रहस्ये हरिबुद्धिन संहितायां प्रतिसंचर वर्ण नाम चतुर्थोऽध्यायः। ओम विष्णुं भास्वत किरीटांगदवलय युगाकल्पाहारोदरांघ्रिं श्रोणी वक्षो सुभूषा मणिमुकुटमः कुण्डलामण्डितांगम् हस्तोद्यतशङ्खचक्राम्बुजगदममलं पीतकौशेयवासो विद्युद्भाभासमानन्देन करसदृशं पद्मसंस्थं नमामि। ये कुण्डभेदः भवता सम्यक् अधिगतं। कस्य कामना भेदेन कीदृशः कुण्डः निर्मीयते और सर्वेषाम् अकामः सर्वकामो वा इत्यादि रीत्या तस्मिन् कुण्डे सर्वेषां भवति अन्तर्भावः। पद्मकुण्डः की कति प्रकारः भवति, अष्टदलात्मकं अथवा षोडशदलात्मकं चतुर्दलात्मकं वा तत् वेद्यादिनिर्माणं। तत्र वेदीनां मानम् अपि उल्लिखितं वर्तते। वेद्याः मानं भवति। कस्य कियत् आहुतीनां कृते कति कीदृशी कीदृशी कियत् माना वेदिः निर्मेया इति अस्माभिः अधीतमासीत्। होमद्रव्यापि इदानीं होमद्रव्य मालती पुष्प इत्यादीनां ये पुरा होमद्रव्यम् आसीत् यद्वा वेदी निर्माणम् आसीत्। न वेदी निर्माणम् अनन्तरं मल्लिका ज्वालति जाति पुष्पैः तावता पश्चात् क्षमापयति। मुमुक्षुजनाधिकारके ग्रन्थे काम्यकर्म विस्तरस्य अनुचितत्वम्। यस्य नो पश्चिमं जन्म यदि वा शंकरः स्वयं तेनेदं लभ्यते विद्या श्रीमद् पंचदशाक्षरी। तो एवं मोक्षजनाधिकारके ग्रन्थे काम्यकर्म विस्तरस्य अनुचितत्वं मन्यमानः तन्त्रान्तरेषु उक्तान् इतोपि अनवधिकान् प्रयोगान् संक्षिप्याः। एते समस्त मंत्र कल्पोक्तेर ध्यान होम जपादिभिः प्रयोगा कथितादेवी सध्यन्त्येव न संशयः। तत्र केचन जिह्वागुणेयन्यायेन यद्वा यावत् विवेक वैराग्य आदिभिः अधिकार परिपाकः यावत् न भवति तावत् काम्यादिषु प्रसक्तिः स्यात् तेनान्तःकरण शुद्धिर्भवति। तो तत्रापि काम्यादिषु अपि भगवता भाष्यकारमते काम्यादिषु अपि आगमरीत्या एव प्रवर्तितव्यम्। कथं यतो हि यत् प्रस्थानान्तरे यत् काम्यप्रयोगाः सन्ति तेषु प्रसक्ताः तस्य तु प्रतिबन्धाः कदानीमपि न नक्ष्यन्ति और तस्य मुख्ये तस्य प्रवृत्तिर्न भविष्यति। अन्यमन्त्रकारणकाः प्रयोगा अनया विद्यया कथं सिद्ध्यन्ति इत्याशङ्क्याः। तत्तद्मन्त्राक्षरस्थाने विद्यामेतां तु विन्यसेत् एतस्यां सन्धितायां तु सिद्धा स्यात् मातृका यतः। तो मातृका अन्यमन्त्राणाम् अस्याः विद्यायाः जपेन अन्यमन्त्रोक्तं फलं कथं प्राप्स्यति इति वीप्सायाम् उच्यते। यत् तंत्रांतरोक्तेषु अन्य मंत्र प्रकरण प्रयोगेषु यत्र मंत्रांतरस्य विनियोगः तत्र सर्वत्र इमामेव पंचदशीं विद्यां न्यसेत्। यथा विघ्नोत्सादनाय गणपतिः तत्रापि गणपतिं न्यसेत्। यदि विघ्नानि अन्यत्र यत् स्यात् विघ्न इति स्थाने यदि विघ्न इति स्थाने गणपति यत् किं भवति वाञ्छाकल्पतायाः प्रयोगं क्रियते अनया साधितो मंत्रः किं भवति श्रीविद्याः साधर्म्यं साधयेत् साधितो मनु।
कृष्ण मंत्र भगवद मंत्रादीनां प्रयोग समये पंचदशी पुटितां गोपाल अष्टादशाक्षर मंत्रादीनां प्रयोगं कुर्यात्। एवं यत् विनियोगादि पुरस्सरं पंचदशी मंत्रेण यत् साध्यते अन्य मंत्रांतरेभ्यः यत् साध्यते तत् पंचदशी मंत्रेण अपि साध्यते। किन्तु अत्र अन्येषां मंत्राणाम् अनुष्ठाने कृते सति तत्र मुख्ये मोक्षे पुरुषार्थे प्रवृत्तिः दुष्करा। अत्र काम्य व्यवहितं तत्र कामनायाः पूर्तेरनन्तरं वा कामनायाः उद्भवस्य समाप्तौ वा मुख्ये मोक्षे प्रवृत्ति नूनं भविष्यति, अवश्यं भावि। तर्हि एव ललितासहस्रनाम्नां सर्वान्ते किं लिखितं? तस्य वाक्स्तम्भनं सद्यः करोति नकुलीश्वरी। तो अस्य कृते पृथक् किञ्चित् बगलामुखी इत्यादि प्रयोगादौ कालः न क्षपणीयः। तस्य ये शत्रवः तेषां निहन्ता शरभेश्वरः। तो शत्रुनिग्रहाय कश्चित् ये किं भवति, ये किं मंत्र एकः वर्तते, शत्रु कृणोष्वपाज इति मंत्राणां भयं ददाति मन्युसूक्तं। मन्युसूक्तस्य पृथक् अनुष्ठानं न कुर्यात्। ब्रह्मविद्यात्मिकायाः रे महात्रिपुरसुन्दर्याः एव आराधनया सर्वं सेत्स्यति। तस्य ये शत्रवः तेषां निहन्ता शरवेश्वरः। और अविचारं कुरुते यस्तु नाम साहस्रपाठकैः निवर्त्य तत्क्रिया तं वै हन्ति प्रत्यङ्गिरा स्वयं। नाम सहस्रनाम्नामेव पारायणं तावत् करणीयम्। यदि कश्चित् क्षुद्रः विचारप्रयोगान् करोति तो तत्गमनार्थं मन्यत् किमपि घोरप्रत्यङ्गिरा विपरीतप्रत्यङ्गिरा श्मशान आदौ गत्वा मुक्तं नाम सहस्रं विहाय तत् न करणीयं, न अनुष्ठेयम्। तद्वत् यः अपि मुख्यत्वात् पंचदशी इत्यस्य एव अनुष्ठानं करणीयम्। अन्यत् अवान्तरफलानाम् अपि तस्मिन्नेव भविष्यति। फलस्य प्राप्तिर्भविष्यति। अवान्तरफलानाम् अपि प्राप्तिः अंजसा भविष्यति। तेषां मूल शाखा किं न्यायः भवति? मूलनिषेचन न्यायः। ये मूल अभिषिक्त मूलस्य सेचनेन पल्लव शाखा प्रशाखा सर्वेषां सेचनं भवति। यदि केवलं शाखानां पत्रादीनाम् एव तावत् शेकं कुर्यात् तेन मूलं शुष्यति। संपूर्णं वृक्षस्य वर्धनं न भविष्यति। अतः एव मूलनिषेचन न्यायेन अथवा मंत्रान्तरैरैव तैः प्रयोगा अनुष्ठीयन्तां न तन्निष्काशनेन यं मंत्र तत्स्थानीये निधीयतां न च मंत्रान्तराणां पुरश्चर्याभावेन कथं तदीय काम्यप्रयोगेषु एतदुपासकस्य अधिकार इति वाच्यं। सर्वेषां मंत्राणां मातृकादेवी शब्दानां ज्ञानरूपिणी। तो अस्य पंचदशी इत्यस्य मंत्रस्य सर्वादौ मातृकापरत्वम् अपि भवति। श्रीविद्यायाश्च मातृकया सह अभेदेन एतत् सिद्धौ तस्यापि सिद्धत्वात् एतत् स्याम्। तत् कथं भवति इति वीप्सायां नारायण अष्टाक्षर पंचाक्षर द्वादशाक्षर और दशाक्षर इत्यादि मंत्राणां पंचदशी जपेनैव तत्तत् मंत्रोक्तानां फलानां प्राप्तिः कथं भवति? ते च मंत्राक्षरा मातृकाक्षरान् मातृकात्मकाः सन्ति। मूलकादि विद्यायाः अपि मातृकामयत्वं तत्र ऐंकार बीजस्य भवति ककारम् आरभ्य छकार पर्यन्तं, तदनन्तरं झकार इत्यारभ्य क्लींकारस्य भवति क्षकार पर्यन्तं, तदनन्तरं भवति शक्तिकूटस्य
शक्ति बीजस्य विनियोगः, ये भुवनेश्वरी क्रम है। अस्मिन् क्रमे तु वाग्भवे भवति, सर्वेषां वाग्भवे कूटे भवति विद्यातत्त्वे क्षकारम् आरभ्य पुरुषतत्त्वपर्यन्तवाच्यानां मकारपर्यन्तस्य, मकारम् आरभ्य और चकारपर्यन्तानां ग्रहणं। मध्यमकूटे भवति शुद्ध पुरुषम् आरभ्य और नियति माया पर्यन्तानाम्, अर्थात चवर्गस्य, और अंतिमे कूटे भवति कवर्गस्य, सदाशिवम् आरभ्य पर्यन्तम्। समयः अधिकः जातः। तो तत्कथनं ये गुरूपदिष्टमार्गेण मातृकान्तरितां न्यसेत् कर्तव्यं परमेशानि सर्वसिद्धिप्रदायकम्। गुरूपदिष्टमार्गेण मातृकान्तरितां न्यसेत्, मातृकान्तरितां यत् अस्य गुरूपदिष्टमार्गः एक मुण्डमाला क्रमः भवति, तत् अकारादिभ्यः आ इति उक्ते सति पश्चात् पञ्चदशीम् उक्त्वा आ पञ्चदशी उक्त्वा पुनः आ एवं का पंचदशी का क्ष पंचदशी क्ष एवं एकवारं सकृत् पुनः क्षकारम् आरभ्य और अकार पर्यन्तं विलोमेन। तदानीं तदनन्तरम् अ क च ट त प य श अष्टवर्गेण अष्टवर्गस्य प्रथमाक्षरैः पुटिता विद्यां जपेत्। तस्य मंत्रमाला इति नामधेयं, मातृकामाला, अक्षमाला। अनया रीत्या जप्ते सति न केवलं विद्यायाः फलं प्राप्यते, अपि तु अन्यमन्त्राणाम् उपासनाजन्यं यत् फलं भवति तच्च प्राप्यते। ओम गणेशपटुकस्तुतारजसहाय कामान्विता स्मरारिवरविष्टरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता सिद्धैस्त्रिभिः कथं भवनमध्यगा त्रिपुरसुन्दरी पातु नः नरवती। अद्य अमावस्या वर्तते इति वा? हाँ, अमावस्या वर्तते। ठीक है। और कहिए दिवाकर जी। जी हाँ जी, नमस्कार महाराज। नमस्कार। ये आपको ये बहुत काम है जी, आपको ये बहुत काम है। अभी हमारा जो ऐसा है 6 बजे तक ठीक रहता है। हाँ, अब ये बहुत बढ़ जाता है मामला। समय हो जाता है, उसके बाद मैंने कहा ना वो 6:45 के आज तो नहीं है, आज और कल क्लास तो नहीं, वो कहता ना अष्टाध्यायी के सूत्र पाठ कर रहे हैं 6:45 इनको 6 बजे ही रोक देना पड़ता है, कुछ ऐसा उपाय करो आप। 5:30 तक ठीक है, उसके बाद हमको थोड़ा जाके संध्या वंदन करने के लिए उपक्रम, हाँ उपक्रम हम सबको करना पड़ता है। सब तो 6 बजे जो है ना, 6 बजे तो बिल्कुल खत्म हो जाना चाहिए। तो 5:30 तक ठीक है, करते हैं कल सारा। हाँ, क्योंकि हमारा उसके बाद वो रूटीन एक है, तो फिर उसके बाद संध्या करके संध्यान करने के पहले थोड़ा सा भी तो करना थोड़ा वो भी है। बिल्कुल बिल्कुल ठीक है, अच्छा बढ़िया। लेकिन पार्ट अच्छा इंटरेस्टिंग है। हाँ इंटरेस्टिंग बहुत अच्छा है, लेकिन क्या करो ये हाँ सही बात। चलो चलिए ठीक है हमारा। आज और कल प्रॉब्लम नहीं है, परसों देखते हैं। अच्छा तो कोई दूसरा कोई काम नहीं है। हाँ सही बात ठीक है नमस्कार। अच्छा नमस्कार। आपको किताब भेजते हैं, वो हमारा एड्रेस मिला है, वो देखते हैं।